अथ गोपीगीतम्। गोप्य उवाचुः जयति तेऽधिकं जन्मना व्रजः श्रयत इन्दिरा साधु तत्र हि दैत्यदृश्यतां त्वां तु धृक्षतां त्वयि धृतासवस्त्वां वचिन्वते व्रजजनार्तिहन् वीरयोषितां निजजनस्मयध्वंसनस्मिता भज सखे भवे किङ्करी स्मनो जलरुहाननं चारुदर्शयन् शरदुदाशये साधुजातसत् सरसिजोधर श्रीमुषादृशा सुरथना तथे शुल्कदासिका वरदने घ्नतो नेह किं वधः विषजलाशयात् व्याळराक्षसात् वर्षमारुतात् वैद्युतानलात् वृषमयात् भयात् विश्वतो मुखात् वृषभते वयं रक्षिता मुहुः स खलु गोपिका नन्दनो भवान् अखिलदेहिनामन्तरात्मधृक् विकसनार्चितो विश्वगुप्तये सख उदेयिवान् सात्वतां कुले विरचिता भयं वृष्णिवर्यते शरणमीयुषां संसृते भयात् करसरोरुहं कान्तकामदं शिरसि देहिनः श्रीकरग्रहम् प्रणथ देहिनां पापकर्षणं तृणचरानुगं श्रीनिकेतनं फणिफणार्पितं ते पदाम्बुजं कृणुकुशेषु नः कृन्धिहृच्छयम् मधुरया गिरा वल्गुवाख्यया बुधमनोज्ञया पुष्करे क्षणा विधिकरीरिमा वीरमुह्यति अधरसीधुना प्याप्ययस्वनः तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहम् श्रवणमङ्गलं श्रीमदाततं भुवि कृणन्ति ते भूरिता जनाः प्रहिसितं प्रिया प्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलं रहसि संविदो या हृदि स्पृशः कुहकनो मनः क्षोभयन्ति हि चलिसि यद्व्रजा चारयन् पशून्नलिनसुन्दरं नाथ ते पदम् शिलतृणाङ्कुरैः सीदति तनः कलिलतामनः कान्तगच्छति दिनपरीक्षये नीलकुन्तलैः वनरुहाननं बिभ्रतावृतं वनचरस्वलं दर्शयन्मुहुः मनसि न स्मरं पीरयच्छसि प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमां पदी चरणपङ्कजं शन्तमं च ते रमणनस्तनेष्वर्पयाधिहन् सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम् इदररागवी स्मारणं नृणां विदरवीरन् ते धतामृतम्
घटति यद्भवावनिः काननं त्रुटियुगायते द्वामपश्यतां कुटिलकुन्तलं श्रीमुखं च ते जडवतीक्षतां पक्ष्मरुदृशां पतिसुतान्वय भ्रातृबान्धवान् अतिविलङ्घ्यते अच्युतागताः गतिविदस्तवो गीतमोहिताः कितवयोषितः कत्स्यजेनिषि रहसि संविदं हृच्छयोदयं प्रहसिताननं प्रेमवीक्षणम् बृहदुरश्रियो वीरवीक्ष्यते मुहिरतिस्पृहा मुह्यते मनः रजवनौकसं व्यक्तिरङ्गते वृजिनहन्त्र्यलं विश्वमङ्गलं भजमनाक्षणस्त्वपरुष्यतां स्वजनुहात्मज यन्हि शूदनम् श्रीशुक उवाच इति गोप्यः प्रगायन्त्यप्रलपन्त्यश्च छिद्रता रुरुदुः सुस्वरं राजन् कृष्णदर्शनलालसाः तामासाविरभूच्छौरिः स्मयमानमुखाम्भुजः पीताम्बरधरस्रग्वी साक्षान्मन्मथमन्मथः इति श्रीमद्भागवते दशमस्कन्धे गोपीगीतं सम्पूर्णम्।